नमस्ते। अद्य मम अन्यः एकः छात्रः हितेन्द्रमहोदयः अस्ति। सः प्रारम्भकक्षां समापितवान्। इदानीं तेन सह संस्कृते सम्भाषणं करोमि। हितेन्द्रमहोदय, स्वागतम्। एतत् पाड्कास्ट् कृते भवतां स्वागतं। कृपया स्वपरिचयं ददातु। भवान् किं कार्यं करोति, कुत्र वसति इत्यादि। प्रथमः नमस्कारः। मम नाम हितेन्द्रः। अहं मुम्बैनगरे जातः। कम्प्यूटर् विज्ञानम् अधीतवान्। प्रायः 16 वर्षपूर्वं सिङ्गापुर् देशे अहं गतः। अधुना सहकुटुम्बम् अहम् अत्र निवसामि। एकस्मिन् विशाले IT कम्पनी मध्ये सोल्यूशन् मैनेजर् इति कार्यं करोमि। भवान् तु भवतः कार्यक्षेत्रं सम्पूर्णतया अन्यत्, परन्तु किमर्थं भवान् संस्कृतं पठति इदानीं? कस्मात् कारणात् संस्कृतं पठितुम् ऐच्छत्? भारतीयशास्त्रेषु महोदय विशाल ज्ञानं स्वयम् अवगन्तुम् इच्छामि। बहु वीडियो अस्ति। वीडियो मध्ये विभिन्न विचारं ददातु, परन्तु न च अन्यस्य आश्रयन्। वीडियो द्वारा भवान् अवगन्तुं न इच्छति, स्वयं अस्माकम् स्वयं अध्ययनम् इच्छामि। अतः एव अहम् अध्ययनं कर्तुं निश्चितवान्। किमपि शास्त्रम् अस्ति वा मनसि? किमपि प्रत्येकं शास्त्रं किमपि अस्ति वा मनसि अध्येतव्यम् एतत् इति? भगवद्गीता, महाभारत, वाक्यवृत्ति, शंकराचार्यजी वाक्यवृत्ति भाष्य। एक वर्ष पूर्वे वीडियो श्रुत्वा बहु रोचते। अतः एव निश्चयवान् स्वयम् अध्ययनं करोमि इति निश्चितवान्। आम्। मम संस्कृतकक्षायाः विषये कथं ज्ञातवान्? इदानीं न स्मरामि। इंटरनेट अन्तर्जालं शोधामि। कक्षा तव किचन वीडियो अपि यूट्यूबे दृष्टा। कक्षायाः समयः अपि सुलभ आसीत्। मम समये कक्षा समये सुलभ आसीत्। अतः सम्मिलितुं निश्चितवान्। मम प्रारम्भकक्षायां भवान् 4 मासपर्यन्तम् आसीत्। कथम् आसीत् अनुभवः? उत्तमम्, अति उत्तमम्। विशेषते सर्वेषां वक्तुम् अवसरः प्राप्तः। विशेषतः भाषात् वक्तुं वार्ता उत्तमम् आसीत्। वक्तुमेव बहवः मां पृच्छन्ति। अहं संस्कृतव्याकरणं सर्वं जानामि, परन्तु वक्तुं केऽपि न सन्ति इति। अतः एव एकः गणः अस्ति चेत्, ग्रूप् अस्ति चेत् बहु सम्यक् भवति परस्परं वार्तालापं कर्तुं। केचन कक्षायां नामाङ्कनं कुर्वन्ति, ते धनमपि यच्छन्ति, परन्तु किं भवति, मध्ये किमपि भवति, तेषां जीवने किमपि भवति, तेषामपि किमपि भवत्येव। अहम् अवगतम्। तत्कारणात् ते मध्ये स्थगयन्ति। भवती मध्ये किञ्चित् न आगतवान्, कुत्रापि यात्रार्थं गतवान् इति मन्ये, परन्तु तथापि भवान् कक्षामेव सम्पूर्णतया न स्थगितवान्। तथा एव अध्ययनस्य अनुवर्तनं कृतवान्। भवान् कथम् एवं कृतवान्? अन्येभ्यः किमपि उपायं वा अथवा निर्देशं वा दातुम् इच्छति चेत् कृपया ददातु। अन्येभ्यः साहाय्यं भवति। सत्यतः अहमपि केचन वर्गाः त्यक्तवान्। अन्य विद्यार्थे
विद्यार्थस्य लाभाय शिक्षितुं समयं समर्पयितुम् अहं मन्ये सर्वप्रथमं निर्णय करणीयः। वास्तवतः समयं दातुं शक्नुवन्ति वा न वा इति महत्त्वपूर्णम् अस्ति। प्रथमं चिन्तनीयं समयं दातुं शक्यते वा न वा। आम् आम्। भवान् कियत् समयम् एतदर्थं स्थापितवान् आसीत् संस्कृताध्ययनार्थम्? अहं केचन सप्ताह 1 घण्टा, केचन 3-4 ध्रुवं नास्ति, केचन समयः नास्ति, कार्यालयकार्यमस्ति, तत्र वीडियो क्लास् अपि न दृष्टवान्। तदेव अहमपि बहुभ्यः वदामि, यदि समयः नासीत् तद् वीडियो पाठान् द्रष्टुं न शक्तवन्तः चेत् लैव् कक्षाम् आगच्छन्तु, तत्र अन्ये वाक्यानि कुर्वन्ति, अन्ये सारांशं वदन्ति, तदेव ज्ञातुं शक्यते। परन्तु व्याकरण वीडियो निश्चितवान् दृष्टवान्। एतत् अन्येभ्यः उपयोगकारी भवति। अन्य सर्वं द्रष्टुं समयः नास्ति चेत् व्याकरणस्य कारणं व्याकरणं भाषास्य मूलम् अस्ति। अहम् एकं वीडियो दृष्ट्वा स्वजन श्वजन विशेषः, कृपया तत् सम्पूर्णतया सर्वेपि अवगच्छेयुः, अतः सम्पूर्णं तद्विषये वदतु। स्वजनः श्वजनः सम्पूर्णश्लोकं न स्मरामि। इदं कारणम् अस्ति, व्याकरणं अतीव महत्त्वपूर्णम् अस्ति। स्वजनः श्वजनः तद्विषये वदति वा? आङ्ग्ले एव वदतु, चिन्ता नास्ति। स्वजनः इत्युक्ते किं, कः अर्थः? स्वजन family, relatives. श्वजन dogs. तथा एव अस्ति सकलं शकलं। सकलम् इत्युक्ते होल्, शकलम् इत्युक्ते आपोसिट् पार्ट्, एकं पार्ट् कृते शकलं। तथा तस्मिन् श्लोके यद्यपि बहु न अधीशेत् तथापि पठपुत्र व्याकरणं स्वजनश्वजनो मा भूत् सकलं शकलं सकृत् तत्रापि सकृत् how to say is not a good word. Sakrit is Sakrit to do well. Shakrit is not exactly that. इदानीं भवान् संस्कृतं पठित्वा अग्रे किं करणीयम् इति भवतः योजना अस्ति? तव अग्रिमवर्गे कक्षायां सम्मिलितुम् आकाङ्क्षा अस्ति। स्केड्यूलस्य प्रतीक्षां करोमि। नित्यं चिन्तनस्य अभ्यासः करणीयः। संस्कृते संस्कृते चिन्तनं करणीयम् इति अस्ति वा भवतः योजना? चिन्तयं केवल अभ्यासे एव शक्यते, उपदेशे न शक्यते। सर्वे किं कुर्वन्ति, मनसि प्रथमं अन्यभाषायां वाक्यं कृत्वा तदनन्तरं तत् संस्कृते मनसि अनुवादं कर्तुं प्रयत्नं कुर्वन्ति। तथा न करणीयं, साक्षात् संस्कृते एव चिन्तनीयम्। अद्भुतः। मम प्रयत्नः निश्चयेन अभ्यासेन निश्चयेन शक्यते। अहं स्मरामि, भवान् कक्षायां यदा आसीत्, अन्यत् बहु भवान् पठति इति मन्ये। यथा
अधः इत्युक्ते एतत् इति अर्थः अस्ति वा इति एकवारं भवान् पृष्टवान्। पूर्णमदः पूर्णमिदं श्लोकात् पृष्टवान्। अनन्तरम् एवं बहु नूतनप्रश्नान् भवान् पृच्छति स्म। तेन कारणेन अन्येभ्यः अपि अन्यछात्रेभ्यः अपि उपयोगाय भवति, ज्ञानवर्धनाय उपयोगकारी अभवत्। बहु सम्यक् आसीत्। धन्यवादः। इदानीम् एतत् पाड्कास्ट् वयं समापयामः। अन्ते किमपि भवान् वक्तुम् इच्छति चेत् कृपया वदतु। अन्तिमम् एकं प्रचलित श्लोक वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। अत्युत्तमं, बहु धन्यवादाः। अहं जनेभ्यः वदामि, इदानीं मम पूर्वतन वीडियो मध्ये वरुण् भारद्वाज उक्तवान्, बहु फ्लुयेण्ट्लि सः उक्तवान्। केचन बहु भीताः भवन्ति, अहं तथा वक्तुं शक्नोमि इति। परन्तु अहम् इदानीं हितेन्द्रमहोदयस्य सम्भाषणम् अपि एकं प्रेरणादायकमेव, यतः सः प्रयत्नं कृत्वा इदानीं वदन् अस्ति, परन्तु सः अभ्यासं कृत्वा अग्रे सरलतया यथा सः स्वमातृभाषां वदति वक्तुं निश्चयेन सर्वैः शक्यते। अग्रे पुनः एकं पाड्कास्ट् कुर्मः हितेन्द्रमहोदय, तदा भवान् मातृभाषा संस्कृते। पठ सरल अस्ति, स्मरणम् अनुवादं सरलं नास्ति। इदानीं भवान् कमपि श्लोकं पठति चेत् तस्य अर्थम् अवगन्तुं शक्नोति वा? बहु गभीर अर्थं नो चेदपि साधारणतया श्लोकस्य अर्थं 70-80% आम्, स्थूलरूपेण ज्ञातुं शक्नोति। उदाहरण मात्र निर्वाणशतकं तव प्रारम्भ क्लास् पूर्ण कृतवान्, निर्वाणशतकं मम पूर्णतस्य अवगतवान्। पूर्णतया अवगतवान् वा? पूर्णतया अवगतवान्, आम्। अद्भुतं। निर्वाणशतकं सरल अस्ति। सरलम्। कक्षायाः पूर्वं यदा पठितवान् तदा अवगन्तुं शक्तवान् वा? Not as much. किञ्चन पाद किञ्चन शब्द शक्यते, कक्षानन्तरे अधिकम्। अन्यत् किमपि एवं श्लोकं भवान् प्रतिदिनं किमपि पठति वा श्लोकान्? इदानीं महिषासुरमर्दिनी स्तोत्रं स्मरण प्रयत्नं करोमि। एकविंशति श्लोक अस्ति, 7 श्लोक स्मरामि। उत्तमं। क्रमशः न स्मरामि। प्रथमं, द्वितीय, तृतीय, 11 and then 14, 15। परन्तु 7 श्लोकः स्मरामि पूर्णतः। संस्कृतस्य पठनस्य कारणात् श्लोकस्य स्मरणं सुलभम् अभवत् इति वदति वा? आम्, श्लोकस्य बहु सुलभः। बहु धन्यवादाः हितेन्द्रमहोदय, आगत्य भवान् बहु सम्यक् उक्तवान्। मम बहु सन्तोषः अभवत् भवता सह उक्त्वा। अनन्तरं कक्षायाम् आसीत्, तदपि बहु सन्तोषस्य विषयः आसीत् मम कृते। बहु धन्यवादाः। अहमपि द्वितीय सेशने पुनर्मिलामः। पुनर्मिलामः।